ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अस्मिन् मन्त्रे ग्रन्थस्य निर्विघ्नसमाप्त्यर्थं मङ्गलाचरणं करोति। अन्वयः ॐ नौ सह अवतु नौ सह भुनक्तु सह वीर्यं करवावहै नौ अधीतं तेजस्वी अस्तु मा विद्विषावहै। ॐ परमेश्वरः नौ आवां सह साकम् अवतु रक्षतु भुनक्तु पालयतु वीर्यं पराक्रमं करवावहै कुर्यावः अधीतं पठितं तेजस्वी वीर्यवत् अस्तु स्यात्। आवां मा निषेधार्थे विद्विषावहै अर्थात परस्परम ईर्ष्यां वा आविष्करवावहै। परमेश्वरः आवां अर्थात गुरु शिष्यो साकम् एव रक्षतु आवां साकम् एव पालयतु साकम् एव पराक्रमं करवावहै। आवां पठितं वीर्यवत् अस्तु स्यात्। आवां निषेधार्थे अव्ययं परस्परं ईर्ष्यां वा आविष्करवावहै। ॐ ऊषन् हवै वाजस्रवसः सर्ववेदसं ददौ तस्य नचिकेता नाम पुत्र आस। अन्वयः ॐ ऊषन् वाजस्रवसः हवै सर्ववेदसं ददौ तस्य नचिकेता नाम पुत्रः आसः। व्याख्या ॐ परमेश्वरः ऊषन् कामयमानः यज्ञफलस्य वजस्रवसः अपत्यं पुत्रः सर्ववेदसं सम्पूर्णधनं ददौ अददात् तस्य वाजस्रवस्य नचिकेता अभिधेयः पुत्रः आत्मज आस बभूव निश्चयार्थे अर्थात कामयमानः यज्ञफलस्य कामनाय हि वाजस्रवसः विश्वजिद् नामकं यज्ञं कुर्वाणः सम्पूर्णधनं दानाय अददात् तस्य अर्थात वाजस्रवस्य नचिकेता आत्मज बभूव इत्यर्थः। तं ह कुमारं सन्तं दक्षिणासु नीयमानासु श्रद्धा विवेशसोऽमन्यात्। अस्मिन् मन्त्रे नचिकेतसः मनसि हि दार्शनिक भावस्य उदयो भवति। अन्वयः दक्षिणासु नीयमानासु तं ह कुमारं सन्तं श्रद्धा विवेश सः अमन्यत्। व्याख्या दक्षिणासु दानद्रव्येषु नीयमानासु आदाय गम्यमानेषु तं नचिकेतसं
श्रद्धा विवेशः भक्ति विवेशः सः कुमारो नचिकेता अमन्यत अचिंतयत। अर्थात नचिकेतसं संत कौमारम दान द्रव्येषु पुरुषैः नीयमानासु गम्यमानेषु तस्मिन् हृदये भक्ति विवेशः स कुमारो नचिकेता अमन्यत अर्थात मनसि अचिंतयत इत्यर्थः। पीतोदका जगदतृणा दुग्धदोहा निरिन्द्रियः आनन्दानां ते लोकास्तान् स गच्छति ताददात्। अन्वयः इमः पीतोदकाः जगदतृणाः दुग्धदोहा निरिन्द्रियः ताददत् सः तान् गच्छति लोकः आनन्दानाम्। संस्कृति व्याख्या। पीतोदकः पीतम उदकम यापितः अर्थात स्वल्प जीवनावशेषत्वात् जगदतृणाः भक्षितं तृणं याभिः स्वल्प आयुषत्वाद् यावदेव भुक्तं तावदेव ताभ्यम् अलम्। दुग्धदोहा दुग्धः दोहा यासां तः अर्थात समाप्त दुग्धा निष्प्रयोजनाः निरिन्द्रियः दुर्बलेन्द्रियः स मम पिता तान् लोकान् गच्छति गमिष्यति ये लोकाः आनन्दानाम् आनन्दरहिताः सन्ति। अर्थात वाजस्रवसा दक्षिणायां दीयमानाः ता वृद्धागा दृष्ट्वा नचिकेता अचिन्तयत् अनेन दानेन किम् यतो इमः पीतोदकाः अर्थात पानीयं स्वल्पजीवनावशेषत्वात् भक्षितं तृणं यापितः स्वल्प आयुषत्वात् यावदेव भुक्तं तावदेव ताभ्यमलम्। दुग्धदोहा यासां ता समाप्त दुग्धा अर्थात निष्प्रयोजनाः प्रसूतिरपि तासां नाशास्यते अत एव निरर्थकाः एता वृद्धागाः ददत् स मम पिता तान् लोकान् गमिष्यति ये लोका आनन्दरहिता सन्ति इत्यर्थः। स होवाच पितरं तात कस्मै मां दास्यतीति द्वितीयं तृतीयं तं होवाच मृत्यवे त्वा ददामीति। अत्र नचिकेतसः कृते प्रश्ने पितुः कोपपूर्वकम् उत्तरं कथयति। अन्वयः सः पितरम् उवाच तात मां कस्मै दास्यति इति। द्वितीयं तृतीयम् उवाच तं उवाच त्वां मृत्यवे ददामीति। सः व्याख्या सः नचिकेता पितरं जनकं तात इत्यर्थः उवाच प्राह तात पितरं मां कस्मै दास्यति मां नचिकेतां स्वपुत्रं कस्मै दास्यति। पुत्रस्तु तं द्वितीयं द्विधा तृतीयं त्रिधा पप्रच्छ उवाच अनन्तरं तं उवाच तत्पिता उवाच
अहं त्वां मृत्यवे यमाय ददामि दास्यामि इत्यर्थः। स नचिकेतः पितरम् उवाच मां भवान् कस्मै दास्यति? तस्मिन्नेवं पृच्छति तत्पिता किञ्चिदपि न प्रत्युवाच। परं पुत्रस्तुतं द्वितीयं द्विधा तृतीयं इति चेत्थमेव प्रपच्छ। अनन्तरं तत्पिता कोपपूर्वकम् उत्तरं कथयति अहं त्वां यमाय दास्यामि इत्यर्थः। बहुनामेमि प्रथमो बहुनामेमि मध्यमः किं स्वदयमस्य कर्तव्यं यन्मयाद्य करिष्यति। अन्वय बहुनां प्रथम एमि बहुनां मध्यम एमि यमस्य किं स्विद् कर्तव्यं यत् मया अद्य करिष्यति। व्याख्या बहुनां पुत्राणां प्रथम एमि अहं प्रथम ज्येष्ठ एमि अस्मि। बहुनां पुत्राणां मध्यम कनिष्ठ एमि अस्मि। यमस्य मृत्योः किं स्विद् किं कर्तव्यं कार्यम् अस्ति यत् मया अद्य अधुना करिष्यति पूर्णं करिष्यति। अर्थात पितुः वचनम् आकर्ण्य नचिकेतः चिन्तयामास यत् बहुनां पुत्राणां ज्येष्ठ एमि अपरेषां बहुनां पुत्राणाम् अहं मध्यमः अस्मि। यमस्य किं कार्यम् अस्ति यत् मया अधुना पिता पूर्णं करिष्यति इत्यर्थः। अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मर्त्यः पच्यते सस्यमिवाजायते पुनः। अस्मिन् मन्त्रे पूर्वजानां सदाचारस्य अनुकरणम् उपदिशति। अन्वयः यथा पूर्वे अनुपश्य तथा अपरे प्रतिपश्य मर्त्यः सस्यम् इव पच्यते सस्यम् इव पुनः आजायते। व्याख्या यथा पूर्वे अस्माकं पूर्वपुरुषाः अनुपश्यत् त्वं विचारय अपरे अन्ये पश्चात् भवः प्रतिपश्य अवेक्षस्व मृत्यः मरणशीलमनुष्यः सस्यमिव पच्यते परिणमति अन्तं च गच्छति सस्यमिवैव पुनरपि आजायते सस्यमिव मनुष्यस्य परिणतिः जरा मरणम् अनन्तरं जन्म अवश्यं भवति। अर्थात तातस्य वचनं श्रुत्वा नचिकेतः अकथयत् अस्माकं पूर्वपुरुषाः आसन् तान् प्रति त्वं विचारय अन्ये च पुरुषाः सन्ति तान् प्रति अवेक्षस्व मरणशीलमनुष्य सस्यम् इव परिणमतम् अन्तं च गच्छति पुनः अपि आजायते मनुष्यस्य परिणतिः जरा मरणम् अनन्तरं जन्म अवश्यं भवति इत्यर्थः। वैश्वानरः प्रविशतीति ब्राह्मणो गृहान्
तस्यैतां शान्तिं कुर्वन्ति हर वैवस्वतोदकम्। अन्वय। ब्राह्मणः अतिथि वैश्वानरः गृहान् प्रविशति, तस्य एतां शान्तिं कुर्वन्ति वैवस्वतोदकं हरः। व्याख्या। वैश्वानरः अग्निस्वरूपं ब्राह्मणं पूज्यो विद्वान्, शान्तिं तृप्तिम् एतां वैवस्वतोदकं सूर्यपुत्रं जलं हरः जलं गृहाण। अर्थात नचिकेता पितुर्वचन अनुसारं यमगृहे समायातः। यमराजस्य परिजनो मन्त्रयामास यत् अतिथि ब्राह्मण पूज्यो यजमानस्य गृहस्थस्य वैश्वानर एव भूत्वा अग्निरूपेण प्रविशति। सः अग्नि एव पूज्यम् आतिथेयम् अर्हति। भूतस्य अग्निरूपस्य अतिथिरेतां शान्तिं कुर्वन्ति। अर्घ्यपाद्य आदिदानेन शान्तिं कर्तुम् अर्हन्ति। अतः वैवस्वतस्य यमः तस्य अतिथिम् उद्देश्यं निर्दिश्यमानं जलं गृहाण तस्य अर्घ्यपाद्यं च दातुम् अर्हसि इति भावार्थः इत्यर्थः। आशा प्रतीक्षे संगतं सुनृतां चेष्टापूर्ते पुत्रपशूश्च सर्वान् एतद्वृङ्क्ते पुरुषस्याल्पमेधसो यस्यानश्नन् वसति ब्राह्मणो गृहे। अस्मिन् मन्त्रे अभ्यागतस्य महिमा अभ्यागतस्य च उपवासात् अनिष्ट संभावनां कथयति। अन्वय। यस्य अल्पमेधसः पुरुषस्य गृहे अनश्नन् ब्राह्मणः वसति, आशा प्रतीक्षे संगतं सुनृताम् इष्टापूर्ते सर्वान् पुत्रपशून् च एतद् वृङ्क्ते। व्याख्या। यमः यस्य अल्पमेधसः तुच्छबुद्धिः पुरुषस्य गृहे गेहे अनश्नन् अभुञ्जानो ब्राह्मणो वसति। आशा प्रतीक्षा चेति स्वर्गादिकम् उद्दिश्य संगतं सत्संगतेः सुनृतां मधुरभाषणस्य इष्टापूर्ति यज्ञादिष्टकर्मणां वृङ्क्ते नश्यति। अर्थात अतिथीनाम् उपेक्षा सर्वेषामपि पुण्यानां फलं क्षीणोतीति प्रतिपादयन् यस्य तुच्छबुद्धे पुरुषस्य गेहे अभुञ्जानो ब्राह्मणो वसति तस्य आशा स्वर्गादिकम् उद्दिश्य कर्मफलानाम् आशा ऐहिकजन्म प्राप्तव्यानां कर्मणां फलं यः प्रतीक्षते तयोर्भेदः सत्संगते मधुरभाषणस्य पुण्यं यज्ञादिष्टकर्मणां च फलानि सर्वान् च पुत्रान् पशूंश्च इदं सर्वम् अपि नश्यति इत्यर्थः।
तिस्रो रात्रि यदवासीद्ये मे अनस्नन् ब्रह्मन्नतिथि नमस्यः नमस्ते अस्तु ब्रह्मन् स्वस्ति मे अस्तु तस्मात् प्रतित्रीन् वरान् वृणीष्व। अन्वय हे ब्रह्मन् नमस्यः अतिथि यत् अनस्नन् मे गृहे तिस्रः रात्रि अवासी। ब्रह्मन् ते नमः अस्तु मे स्वस्ति अस्तु तस्मात् त्रीन् वरान् प्रतिवृणीष्व। व्याख्या ब्रह्मन् हे ब्राह्मणः अतिथिः नमस्य नमस्कार योग्यः अनस्नन् अभुञ्जान मे गृहे मदीयगृहम् इत्यर्थः। तिस्रो रात्रि अवासीः एकैकां रात्रिं प्रति रात्रि इत्यर्थः। मे स्वस्ति मम कल्याणं भवतु। वरान् त्रीन् वरान् प्रतिवृणीष्व। उररी कुरु अर्थात स्वीकुरु। अतिथिम् उपेक्षमाणो यमो अनुतप्यमानो नचिकेतसं व्याजहार। हे ब्राह्मण त्वं नमस्यो अतिथिरभ्यागतो असि यत् अभुञ्जान एवं मे गृहे तिस्रो रात्रिः अवासीर् अवसः इति मे महान् संतापः। त्वां नमस्करोमि आत्मनः अपराधं क्षमयितुं भवन्तम् अतिथिं च। अधुना त्वदाराधनेन मे मम स्वस्ति भवतु। त्वं त्रीन् वरान् प्रतिवृणीष्व अर्थात् त्रीन् वरान् स्वीकुरु। यतः त्वया तिस्रः रात्रि अनश्नता यापिताः अतः प्रतिरात्रम् एकं वरं प्रति गृहाणेति इत्यर्थः भावार्थः। शान्तसंकल्पः सुमना यथा स्याद् वीतमन्युर्गौतमो माभिमृत्यो त्वत्प्रसृष्टं माम् अभिवदेत् प्रतीत एतत्त्रयाणां प्रथमं वरं वृणे। अत्र अस्मिन् मन्त्रे यमः नचिकेतसं प्रथमं वरं याचितुं कथयति। अन्वयः हे मृत्यो यथा गौतमः मा अभि शान्तसंकल्पः सुमनः वीतमन्युः स्यात् त्वत् प्रसृष्टं मा अभि प्रतीतः वदेत् एतत् त्रयाणां प्रथमं वरं वृणे। व्याख्या मृत्यो हे यमराज गौतम वाजस्रवसः गौतमवंशे समुत्पन्नः माभि मां प्रति शान्तसंकल्पः शान्तविचारः सुमनः प्रसन्नचित्तः वीतमन्युः क्रोधरहितः स्यात् भवेत् त्वत्प्रसृष्टं तदविमृष्टे प्रतीतः प्रसन्नमना
अभिवदेत अभिनंदेत। त्रयाणाम त्रयाणाम संख्या इत्यर्थः। वृणे याचामि, अर्थात यमेन वरगृहाणायोपाचितो नचिकेता यमं प्रथमं वरं याचते। हे यमराज, गौतम यथा गौतमो वाजस्रवसः मे पिता शान्तसंकल्पः सुमना स्वस्थचित्तः वीतमन्युरवीतक्रोधविगतरोषः इति भावः स्यात्। तथा च त्वत्प्रशस्तं मां प्रसन्नमना सन् अभिनन्देत्। एतत् अहं त्रयाणां वराणां मध्ये प्रथमं वरं याचामि इत्यर्थः। यथा पुरस्ताद् भविता प्रतीतः औद्दालकीरारुणिर्मत्प्रसृष्टः सुखं रात्रिः शयितावीतमन्युस्त्वां दद्रशीवान् मृत्युमुखात् प्रमुक्तम्। अन्वय। मत् प्रसृष्टः औद्दालकिः आरुणिः पुरस्तात् यथा प्रतीतः भविता मृत्युमुखात् प्रमुक्तं त्वां दद्रशीवान् वीतमन्युः रात्रि सुखं शयिता। व्याख्या। मत प्रसृष्टो मम कृपयाविष्ट औद्दालकिः उद्दालकवंशोत्पन्न आरुणिः अरुणस्यापत्यम् पुरस्तात् यथा यथा पूर्वं प्रतीतः विश्रब्धः भविता भविष्यति मृत्युमुखात् यमात् प्रत्यागतं त्वां दद्रशीवान् दृष्टवान् वीतमन्युः क्रोधरहितः रात्रिः सुखं सुखपूर्वकं शेष्यति इत्यर्थः। नचिकेतसे प्रथमं वरं ददानो यमः तं आह मत् कृपयाविष्ट उद्दालकवंशोत्पन्नः आरुणिः त्वत्पिता यथा यथा पूर्वं प्रतीतः त्वां प्रति भविष्यति। एवं च मृत्युमुखात् प्रत्यागतं त्वां दृष्टवान् क्रोधरहितः सह रात्रि सुखपूर्वकं शेष्यति। स्वर्गे लोके न भयं किञ्चिनास्ति न तत्र त्वं न जरया बिभेति उभे तीर्त्वा असनाया पिपासे शोकातिगो मोदते स्वर्गलोके। अस्मिन् मन्त्रे द्वितीयवरयाचनां कथयति। अन्वयः। स्वर्गे लोके किञ्चिन् भयं नास्ति न तत्र त्वं न जरया बिभेति अश्नाया पिपासे उभे तीर्त्वा शोकातिगः स्वर्गलोके मोदते। व्याख्या। स्वर्गलोके अजर अमरत्वलोके किंचिदपि भयं नास्ति कष्टं नास्ति त्वं मृत्युरपि नास्ति न जरया वृद्धतया बिभेति अभिभूतो अश्नायां बुभुक्षां पिपाशां तृषां तीर्त्वा उभे तीर्त्वा अतिक्रम्य शोकातिगः शोकादतितरां निष्क्रान्तः
स्वर्गलोके मोदते, स्वर्गलोके प्रसीदति। अर्थात नचिकेता प्राह स्वर्गलोके किंचिदपि भयं नास्ति, तत्र मृत्युरपि नास्ति, स्वर्गस्थानम् अजर अमरत्वात् न तत्र वार्धक्यस्य मृत्योर्वा भयम् अस्ति। तथा च बुभुक्षां तृषां च उभे अतिक्रम्य शोकादितरां निष्क्रान्तः स्वर्गलोके प्रसीदति। स्वर्गे अजरः अमरश्च भूत्वा बुभुक्षां पिपासां च परिहाय सर्वतो भावेन सुखम् एव शाश्वतं भुङ्क्ते इति भावः। स त्वम् अग्निं स्वर्गमध्ये मृत्यो प्रब्रूहि तं श्रद्धानाय मह्यं स्वर्गलोका अमृतत्वं भजन्ति एतद्वितीयेन वृणेवरेण। अन्वय, हे मृत्यु, स त्वं स्वर्ग्यम् अग्निम् अध्येसि तं श्रद्धानाय मह्यं प्रब्रूहि स्वर्गलोकाः अमृतत्वं भजन्ति एतद् द्वितीयेन वरेण वृणे। व्याख्या। मृत्युः हे यमराजः स्वर्ग्यं स्वर्गाय हितम् अग्निम् अध्येसि स रहस्यं वेत्सि श्रद्धानाय श्रद्धाभावे मह्यं प्रब्रूहि प्रकर्षेण विस्तारेण ब्रूहि स्वर्गलोकाः स्वर्गगताः मनुष्या अमृतत्वं भजन्ते अमरतां प्राप्नुवन्ति। अर्थात स्वर्गस्य हेतुभूतग्निं जिज्ञासमानो नचिकेतः तस्यैवानुष्ठानं विधिं च यमं पृच्छन् आह। हे यमराज, सः प्रथितस्त्वं स्वर्गाय हितम् अग्निमिति शेषः सः रहस्यं वेत्सि। जानन्नपि अहं यमः खलु न वक्तुं शक्नोमि, अतः श्रद्धानाय मह्यं प्रब्रूहि। अर्थात विस्तारेण ब्रूहि। स्वर्गगताः मनुष्याः अमरतां प्राप्नुवन्ति, अतः एव अग्निसम्बन्धिनं ज्ञानम् अहम् एतेन द्वितीयेन वरेण वृणे इत्यर्थः। प्रते ब्रवीमि तदुमे निबोध स्वर्गमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमथो प्रतिष्ठां विद्धि त्वमेतं निहितं गुहायाम्। अत्रः यमदेवः नचिकेतसम् अग्निविद्यां ददाति। अन्वयः, नचिकेतः प्रजानन् स्वर्ग्यम् अग्निं ते प्रब्रवीमि तदुमे निबोध त्वम् अनन्तलोकाप्तिं प्रतिष्ठाम् एतं गुहायां निहितं विद्धि। व्याख्या। प्रजानन सम्यक्तया जानन् स्वर्ग्यम् अग्निं स्वर्गहेतुकं ते तव प्रब्रवीमि सविस्तरं कथयामि निबोध निशेषेण जानीहि। प्रतिष्ठाम् अनन्तलोकाप्तिम् अनन्तलोकान्तमाप्तिः
गुहायां गह्वरे निहितं तिरोहितं विद्धि जानीहि। अर्थात यमः नचिकेतसम् आह, हे नचिकेतः, प्रजाजनप्रकर्षेण जनान् सम्यक्तया जानन् स्वर्ग्यम् अग्निं त्वत्पृष्ठम् अहं यमराजः ते तव सविस्तरं कथयामि। अथ मे मत्तो निबोधः त्वम् एतम् अग्निम् अनन्तलोकाप्तिं प्राप्तिरनेन एवं च जगतः प्रतिष्ठाम्। गुहायां निहितं तिरोहितं सामान्यैः पुरुषैः ज्ञातुम् अशक्यं विद्धि जानीहि इत्यर्थः। लोकादिमग्निं तमुवाच तस्मै या इष्टका यावतीर्वा यथा वा स चापि तत्प्रत्यवदत् यथोक्तम् अथाच मृत्यु पुनरेवाह तुष्ट। अन्वय तं लोकादिम् अग्निं तस्मै उवाच यः यावतीर्वा यथा वा इष्टकाः स अपि च तत् यथोक्तं प्रत्यवदत् अथ तुष्टः मृत्यु। एवं पुनः अस्य आह व्याख्या तं लोकादिकं लोकनामादि अग्निं प्रथम अग्निं तस्मै नचिकेतसे उवाच आचचक्षे यः यावती यथा वा इष्टकानां चयनविधिः नचिकेतः तत्सर्वं प्रत्यवदत् प्रत्युवाच अथ तुष्टः सन्तुष्टः मृत्युः यम एव पुनः अस्य नचिकेतस्य प्राह। अर्थात तमलोकस्य विश्वस्यादिं प्रथमम् अग्निम् आदौ जायमानं विराट रूपम् अग्निम् इति शंकरः तस्मै नचिकेतसे यमः उवाच यः यावती यथा वाष्टिकानां चयनविधिः ततः सन्तुष्टः प्रीतुः मृत्युः यमः एव पुनः अस्य नचिकेतस्य प्राह इत्यर्थः। तमब्रवीत् प्रीयमाणो महात्मा वरं तवेहाद्य ददामि भूयः तवैव नाम्ना भवितायम् अग्निः स्रङ्कां चेमामनेकरूपां गृहाण। अत्र अस्मिन् मन्त्रे यमराजः नचिकेतसं नचिकेता नाम्ना अग्नि विद्याख्यातेः आशीर्वादं कथयति। अन्वय प्रीयमाणः महात्मा तम् अब्रवीत् तव इह अद्य भूय वरं ददामि अयम् अग्निः तव एकनाम्ना भविता इमां च अनेकरूपां श्रृङ्कां गृहाण। व्याख्या प्रीयमाणः नितरां सन्तुष्टः महात्मा आचार्यः तं नचिकेताम् अब्रवीत् उवाच तव ते इह अद्य इदानीं भूयः पुनरपि वरं भविताः तवैव नाम्नः प्रसिद्धः अनेकरूपां विविधग्रथनप्रकाराः स्रङ्कां मालां गृहाण स्वीकुरु। अर्थात प्रीयमाणो नितरां सन्तुष्टो महात्मा यमस्तम् अब्रवीत् तव ते इह अद्य इदानीं भूय पुनरपि वरं ददामि अयं वरः अतिरिक्त एव वेदितव्यः अग्नेराराधनविद्यादिकं यथोक्तं प्रतिवदते
नचिकेतसे प्रीयमाणेन यमेनातिरिक्तम् एवयं वरो दत्तः। अयम् अग्निः यथोक्तप्रकारः तवैव नाम्ना भवितः प्रसिद्धम् एष्यति। इत्येथम् इमाम् अनेकरूपां विविधग्रथनप्रकाराम् अनेकरूपां शृङ्कां मालां त्वं गृहाणः अर्थात् स्वीकुरु इत्यर्थः। तृणाचिकेतास्त्रिभिरेत्य सन्धिं त्रिकर्मकृत्तरति जन्म मृत्यु ब्रह्मयज्ञं देवमीड्यं विदित्वा निचाये मां शान्तिमत्यन्तमेति। अन्वय तृणाचिकेतः त्रिभिः सन्धिम् एत्य त्रिकर्मकृतः सः जन्म मृत्यु तरति। ब्रह्मयज्ञम् ईड्यं देवं विदित्वा इमां निचायः अत्यन्तं शान्तिम् एति। तृणा अर्थ व्याख्या। तृणाचिकेत त्रिधा नचिकेतः नचिकेतसम् अग्निम् आराधयन् मात्रा पित्रा आचार्येण एभिः त्रिभिः देवैः दीयमानं त्रिकर्मकृतं यज्ञः वेदाध्ययनं दानम् इति कर्मत्रयं जन्म मृत्यु जन्म मरणाभ्यां ब्रह्मयज्ञं ब्राह्मणः जनितं ईड्यं देवं स्तुत्य अग्निं विदित्वा ज्ञात्वा इमां निचाय इमां प्रक्रियां फलम् अत्यन्तं शान्तम् एति प्राप्नोति। यमः यः कश्चित् त्रिधा नाचिकेतः समग्निम् आराधयन् मात्रा पित्रा आचार्येण च एभिः त्रिभिः देवैः परामर्श परिपालयन् त्रिकर्मकृतयज्ञः जन्म मृत्यु अर्थात जन्म मरणाभ्यां मुक्तः भवति। ब्रह्मयज्ञं जनितम् ईड्यं स्तुत्यमग्निं विदित्वा इमां प्रक्रियां फलं निश्चयपूर्वकम् अधिगत्य पुरुषः अत्यन्तं शान्तिं प्राप्नोति इत्यर्थः। तृणाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्वान् चिनुते नाचिकेतं स मृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके। अत्र यमराजा नचिकेतसम् अग्नि उपासना विधिं कथयति। अन्वय तृणाचिकेतः एतत्त्रयं विदित्वा यः विद्वान् नाचिकेतम् एवं चिनुते स मृत्युपाशान् पुरतः प्रणोद्य शोकातिगः स्वर्गलोके मोदते। व्याख्या। तृणाचिकेतः त्रिधा पूर्वोक्त अग्निम् एतत्त्रयम् अग्निं वर्णितं नाचिकेतम् अग्नि इत्यर्थः एवं चिनोति मृत्युपाशान् मरणजालात् पुरतः प्रपोद्य अभिमुख प्रमोच्य शोकातिकः शोकम् अतिक्रम्य मोदते प्रसीदति इत्यर्थः। यः कश्चित् त्रिधा नाचिकेतसेनाग्निना यजमानस्त्रयम् एतत् उपर्युक्तप्रकारं विद्वान् जानन् नाचिकेतसमग्निं चिनोति। यथाविधि पूजनम् आचरितम् इष्टकाद्यः चिनोति सः मृत्युपाशात् पुरतः अभिमुख प्रमोच्य शोकम् अतिक्रम्य स्वर्गलोके प्रसीदति इति भावार्थः। एष ते अग्निर्नचिकेतः स्वर्ग्यो यमव्रणीथा द्वितीयेन वरेण
एतम् अग्निं तवैवं प्रवक्ष्यन्ति जनासः तृतीयं वरं नचिकेतो वृणीष्व। अन्वय नचिकेतः एष ते स्वर्ग्यः अग्निं यं द्वितीयेन वरेण अवृणीथा जनासः एतम् अग्निं तव एव प्रवक्ष्यन्ति। नचिकेतः तृतीयं वरं वृणीष्व। व्याख्या हे नचिकेतः एष ते तव स्वर्ग्यो अग्निः स्वर्गहेतुको नाचिकेतसो अग्निः यम अग्निं द्वितीयेन वरेण द्वितीयं वरं कृत्वा अवृणीथा अयाचथा जनासः जनाः एतम् अग्निं तवैव प्रवक्ष्यन्ति कथयिष्यन्ति। हे नचिकेतः तृतीयवरं याचस्व। अर्थात हे नचिकेतः तव स्वर्ग हेतु को नाचिकेतसो अग्नि यम अग्निं यद विषि त्वं द्वितीयेन वरेण स्वकीयं द्वितीयं वरं कृत्वा अयाचथा जनाः एतम् अग्निं तवैव नामनः कथयिष्यन्ति। अधुना हे नचिकेतः त्वम् आत्मनः तृतीयं वरं याचस्व इत्यर्थः। येयं प्रेते विचिकित्सा मनुष्ये अस्ति तेके नायम् अस्तीति चैके एतद्विद्यामनुशिष्टस्त्वयाहं वराणाम् एष वरस्तृतीयः। अस्मिन् मन्त्रे नचिकेता यमं तृतीयवररूपे आत्मरहस्यविषये उपदिष्टुं कथयति। अन्वय मनुष्य प्रेते या इयं विचिकित्सा एके अस्ति इति एके च अयं नः अस्ति इति अहं त्वया अनुशिष्टः एतत् विद्यां वराणाम् एषः तृतीयवरः। व्याख्या मनुष्य प्रेते मनुष्य मृते विचिकित्सा संशयः एके केचित् मनुष्याः अस्ति नास्ति पुनर्नास्ति इत्यर्थः। अनुशिष्टः उपदिष्टः विद्यां जानीयाम। अर्थात नचिकेता यमम् आह मनुष्ये प्रकर्षेण अत्यन्तं यथा स्यात् तथा इते गते मृते सति इति भावः। या इयं विचिकित्सा संशयः अस्ति तम् एव संशयं विवर्णयन् आह एके केचिदाचार्याः मृतम् अस्ति इति एके अपरे पुनर्नास्ति इति प्रतिपादयन्ति। अहं त्वया उपदिष्टः एतद्विषये निश्चयात्मकं विद्यां जानीयम् इति वराणाम् एषः तावत् तृतीयो मे वरो अस्ति इत्यर्थः। देवैरत्रापि विचिकित्सितं पुरा न हि सुज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोऽसि रतिमासृजैनम्। अन्वयः पुरा देवैः अपि अत्र विचिकित्सितम् एषः धर्मः अणु न हि सुविज्ञेयं नचिकेतः अन्यं वरं वृणीष्व मा उपरोसि इति एनं मा अतिसृज। व्याख्या पुरा प्राचीनकाले विचिकित्सं संशयितुम् एषः धर्मः एषः धर्मरहस्य अणु सुसूक्ष्मं सुविज्ञेयं सम्यक् ज्ञातुं मा निषेधार्थे उपरोसिः अनुरोधं मा कुरु अतिसृज विमुञ्च।
प्राचीनकाले देवैरपि अत्र अस्मिन् विषये संशयितुम् आसीदिति। यतो हि एषः धर्मः सुसूक्ष्ममतो वर्णयितुं न शक्यते, न हि सुविज्ञेयं, न सम्यक् सुखेन वा ज्ञातुं शक्य, नाप्यवबोधनीयं सुकुमारधियां वर्तते। हे नचिकेत, त्वम् अन्यं वरं वृणीष्व, मामस्मिन् विषये अनुरोधं मा कुरु, माम् एतस्मान् मुञ्चे इत्यर्थः। देवैरत्रापि विचिकित्सितं किल, त्वं च मृत्यो यन् सुविज्ञेयमथ, वक्ता चास्य त्वादृगन्यो न लभ्यो, नान्यो वरस्तुल्य एतस्य कश्चित्। अस्मिन् मन्त्रे नचिकेता अन्यं वरं न याचितुं कथयति। अन्वयः मृत्यो अत्र देवैः अपि विचिकित्सितं किल, त्वं च यं सुविज्ञेयं न आत्थ, अस्य च त्वादृग् अन्यः वक्ता न लभ्यः, अन्यः कश्चित् वरः एतस्य न तुल्यः। व्याख्या। विचिकित्सितं संशयितुं, सुविज्ञेयं सम्यक् ज्ञातुम्, आत्थ कथयसि। अस्य रहस्यं त्वादृश अन्यः वक्ता उपदेष्टा न लभ्यः न प्राप्यः, कश्चित् अन्यः एतस्य वरस्य तुल्यः समानः। अर्थात नचिकेता उवाच, हे मृत्यो, यम् अत्रास्मिन् विषये देवैरपि पुरा विचिकित्सितं संशयितम् आसीत्, तथा च त्वं यत् सुविज्ञेयं नासतीत्येमात्थ कथयसि। मयापि अस्मिन् विषये अन्यः कश्चित् त्वादृशः उपदेष्टा न प्राप्यः, मृत्योर्नियन्ता त्वमेव अस्मिन् विषये समुपदेष्टुम् अर्हसि। अत एव एतस्य वरस्य तुल्यः समानः कश्चित् अन्यो वरो नास्ति इत्यर्थः। शतायुषः पुत्रपौत्रान् वृणीष्व, बहून् पशून् हस्तिहिरण्यमस्वान्, भूमेर्महदायतनं वृणीष्व, स्वयं च जीव शरदो यावदिच्छसि। अन्वयः शतायुषः पुत्रपौत्रान् बहून् पशून् हस्तिहिरण्यमस्वान् वृणीष्व, भूमेः महत् आयतनं वृणीष्व, स्वयं च यावत् शरदः इच्छसि जीव। व्याख्या। शतायुषः शतवर्षजीविनः, पुत्रपौत्रान् पुत्रान् पौत्रांश्च, बहून् पशून् हस्तिहिरण्यमस्वान् हस्तिहिरण्यअस्वांश्च वृणीष्व, याचस्व, महत् आयतनं महत् विस्तारं, शरदः अनेकवर्षाणि यावद् इच्छसि जीवितुं, जीवः अर्थात शतं जीवेम शरदा। व्याख्या। अर्थ
हे नचिकेतः त्वं तृतीयेन वरेण शतवर्षजीविनः पुत्रान् पौत्रांश्च बहून् पशून् तद्यथा हस्तेन हिरण्यं स्वर्णं तथा च अश्वान् याचस्व। भूमि पृथिव्या महदायतनं खण्डं वृणीष्व स्वयं च आत्मनो अर्थे यावत् शरदः जीवितुम् इच्छसि तावत् जीव। आत्मनो अर्थे इच्छाधीनं जीवनं याचस्व परं मैनं वरं वृणीष्व। भावार्थ एतत् तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च। महाभूमो नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि। अत्र भौतिकसुखप्रदायक पदार्थानां प्रलोभनेन नचिकेतसः परीक्षां कृत इति कथयति। अन्वयः यदि एतत्तुल्यं वरं मन्यसे वित्तं चिरजीविकां च वृणीष्व। नचिकेतः त्वं महाभूमो एधि त्वा कामनां कामभाजं करोमि। व्याख्या एतत्तुल्यम् एतत्सदृशं चिरजीविकां दीर्घजीविकां वृणीष्व याचस्व एधि भव। कामानां ऐहिकानाम् इच्छानां कामभाजं यथेच्छं भोक्तारं करोमि यम इत्यर्थः। अर्थात यमः पुनः आह हे नचिकेतः यदि त्वं मद उक्तं वरम् एतत्तुल्यं स्वकीयस्य मृत्युरहस्यज्ञानस्य तुल्यं मन्यसे तर्हि त्वं वित्तं द्रव्यादिकं चिरजीविकां च याचस्व स्वीकुरु। तथा च हे नचिकेता त्वं महाभूमौ प्रथितायाम् एधि भव तत्र स्वामित्वेन तस्याधिपत्यं स्वीकुरु। इत्थमहं त्वां सर्वेष्वां कामानाम् ऐहिकानाम् इच्छानां कामभाजं यथेच्छं भोक्तारं करोमि इत्यर्थः। ये ये कामा दुर्लभा मर्त्यलोके सर्वान् कामान् छन्दतः प्रार्थयस्व। इमा रामः सरथा सतूर्या न हि दृशा लम्भनीया मनुष्यैः आभिर्मत् प्रत्ताभिपरिचारयस्व नचिकेतो मरणं मानुप्राक्षि। अन्वयः ये कामा मर्त्यलोके दुर्लभा सर्वान् कामान् छन्दतः प्रार्थयस्व। इमः सरथा सतूर्याः रामः ईदृशाः मनुष्यैः न हि लम्भनीयाः मत् परिचारयस्व नचिकेतः मरणं मा अनुप्राक्षि। व्याख्या ये कामाः भोगाः मर्त्यलोके मनुष्यलोके दुर्लभः कठिनः सर्वान् तान् कामान् कामः छन्दतः इच्छानुसारं प्रार्थयस्व याचस्व। सरथा रथयुक्ता ईदृशाः
इमास्ततः लावण्ययुक्तः न लम्बनीयः न प्रापणीयः मत्प्रत्ताभिः मददत्ताभिः परिचारयस्व परिचर्यां सेवां कारय मा गतम् अनुप्राक्षी मा पृच्छ। अर्थात यमः पुनः नचिकेतसं प्राह ये कामा भोगाः मर्त्यलोके दुर्लभाः सन्ति तान् सर्वान् त्वम् इच्छानुसारं यावत् प्रार्थयस्व मां तान्वहं सर्वान् तुभ्यं दातुं शक्नोमि। इमासमुपस्थितः सर्थाः सतूर्याः रथैः सहितः रामः नार्यः सन्ति तः त्वं यथेच्छम् आदद्यः हीयतः ईदृशा यथाप्सरसः इमः तथा लावण्ययुक्ताः मनुष्यैः न प्रापणीयाः मत्प्रत्ताभिः मद्दत्ताभिः आभिरप्सरोभिः परिचर्यां सेवां कारय। परंतु हे नचिकेतः मरणम् अनन्तरम् आत्मनः सत्ताविषयकं प्रश्नं मा पृच्छ इत्यर्थः। स्वभावमर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वजीवितम् अल्पमेव तवैव वाहास्तव नृत्यगीते। अन्वयः अन्तक यत् एतस्वभावः मर्त्यस्य सर्वेन्द्रियाणां तेजः जरयन्ति अपि सर्वं जीवितम् अल्पम् एव वाह तव एव नृत्यगीते तव। व्याख्या अन्तक यमराजः एतत् इमे सर्वे भावास्तावत् स्वभावा क्षणभङ्गुराः सर्वेन्द्रियाणां सम्पूर्ण इन्द्रियाणां तेजः शक्तिं जरयन्ति नाशयन्ति वाह अस्वः तवैव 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 नृत्यगीते नृत्यं गीतञ्च इति। अर्थात नचिकेता यमम् आह, हे अंतक यम, इमे सर्वे भावास्तावत् सोमा भाव क्षणभङ्गुरा इति भाव। यद्मर्त्यस्य मनुष्यस्य सर्वेषाम् इन्द्रियाणां तेजः नाशयन्ति सर्वजीवितं जीवनम् अल्पमेव अस्ति। अतः इमे वाह अर्थात अश्वा तवैव समीपे सन्तु त्वत्पार्श्वे एव तिष्ठन्तु। इमे नृत्यगीते च यत्त्वया मह्यं दातुं प्रतिश्रुतं तत् सर्वमपि तवैव समीपे अस्तु इति भावार्थः। न वित्तेन तर्पणीयो मनुष्यो लप्स्यामहि वित्तमद्राक्ष्मचेत्त्वा जीविष्यामो यावदिशिष्यसि त्वं वरस्तु मे वरणीयः स एव। अन्वयः मनुष्यः वित्तेन न तर्पणीयः चेत् त्वा अद्राक्षं वित्तं लप्स्यामहे यावत् त्वम् ईशिष्यसि जीविष्यामः मे वरणीयः वरः
तु स एव। व्याख्या। वित्तेन धनेन तर्पणीयः संतोषं प्राप्नोति इत्यर्थः। ऐद्राक्षं द्रक्ष्यामः लप्स्यामहि प्राप्स्यामः ईशिष्यामि स्वामिना इत्यर्थः। जीविष्याम जीवनम् अस्ति मे नचिकेताः वरणीयः प्रार्थनीयः। अर्थात नचिकेता आह मनुष्यः धनेन कदापि न संतोषं प्राप्नोति चेत् यदि त्वां द्रक्ष्यामः तदा सर्वं वित्तं प्राप्स्यामः। यावत् त्वम् ईशिष्यसि तावद् एव वयं जीविष्यामः। त्वदधीनं यस्माकं जीवनम् अस्ति अतः प्रार्थनीयः स एव वर अस्ति। भावार्थ। अजीर्यतामृतानामुपेत्य धीर्यन्मर्त्यः क्वथस्थ प्रजानन् अभिध्यायन् वर्णरति प्रमोदा नति दीर्घे जीविति को रमेत्। अस्मिन् मन्त्रे अत्र नचिकेता द्वारा शाश्वता आत्मज्ञानस्योपादेयतायाः वर्णनं कथयति। अन्वय। क्वधस्थ जीर्यन्मर्त्यः प्रजानन् अजीर्यताम् अमृतानाम् उपेत्य वर्णरति प्रमोदान् अभिध्यायन् कः अतिदीर्घे जीविते रमेत्। व्याख्या। क्वधस्थ मृत्यलोके इत्यर्थः। अधस्थः सम्यक्तया जानन्। कः अधस्थः मर्त्यलोके जीर्णां भूत्वा प्रजानन् सम्यक्तया जानन् अजीर्यताम् अजराणाम् अमृतानाम् अमराणाम् उपेत्य गत्वापि वर्णरति प्रमोदान् सौन्दर्यस्य प्रेमभावस्य विलासान् अभिध्यायन् चिन्तयन् अतिदीर्घे अत्यन्तदीर्घे जीविते जीवने रमेत रतिं कुर्यात्। अर्थात पृथिव्या अद्य नीचैः तिष्ठति इति क्वधस्थ। जीर्णो भूत्वा मरणशीलः सर्वनश्वरं प्रजानन् अनुभवेन सम्यक्तया जानन् अजराणाम् अमराणां गत्वापि सर्वमनुभवसिद्धं नश्वरत्वं वेद एव। अतः तत्रामरलोके गत्वापि वर्णस्य प्रेमभावस्य च विलासान् तद्हेतुभूता अप्सरसः इत्यर्थः। चिन्तयन् को नाम अतिदीर्घं जीवने रमेत् रतिं कुर्यात्। भावार्थः। यस्मिन्निदं विचिकित्सन्ति मृत्यो यस्सां परायि महति ब्रूहि नस्तत् यो अयं वरो गूढमनुप्रविष्टो नान्यं तस्मान्नचिकेता वृणीति। अन्वय। मृत्यो यस्मिन् इदं
विचिकित्सन्ति यत् महति साम्पराये तत् न ब्रूहि। यः अयं वरः गूढम् अनुप्रविष्टः तस्मात् अन्यं नचिकेता न वृणीते। इदं व्याख्या इदम् उपरितनं प्रकारं पुरुषाः विचिकित्सन्ति संशयं कुर्वन्ति साम्पराये परलोकविषये गूढं गूढरहस्ययुक्तम् अनुप्रविष्टा प्रविष्टा इत्यर्थः न वृणीति न दातुम् इच्छति। अर्थात हे यमराज, यस्मिन् विषये इदम् उपरितं प्रकारं पुरुषाः विचिकित्सन्ति महति गूढे महाविशेषसहितस्य सत्ता वा असत्ता वेति प्रश्न एव मे अभिमतः। तत्तमेव नो अस्मान् ब्रूहि कथया। अयं हि मे वरः गूढं यथा स्यात् तथा अनुप्रविष्टः दर्शनपथं नावतरति। अतः तस्मादन्त्यं वरं नचिकेता न दातुम् इच्छति। नचिकेता नन्वहं सर्वमपि त्यक्त्वा त्वां मृत्युम् उपागतोऽस्मि। अतः इदमेव रहस्यं मया त्वत्तो वेदनीयम् इति भावार्थः। इति प्रथमा वल्ली सम्पूर्णः।